अग्रिमः खण्डः अस्य अध्यायस्य अस्ति आभ्यन्तरप्रयत्नाः इति। तत्र गतवर्गे अस्माभिः स्थानानां विषये ज्ञातम्। ईचु यशानां तालु इत्युच्यते। तत्र ई चकारः च वर्गवर्णाः यश सर्वेषामपि तालु एव स्थानं। तथापि तेषाम् उच्चारणं पृथक् पृथक् भिद्यते किल। इकारः भिन्नः अस्ति, च छ ज झ ज्ञ इति भिन्नः अस्ति। किमर्थं सः भेदः कुतः आगच्छति इति चिन्तनीयम्। यदि स्थानं समानं, यदि स्थानमात्रम् उच्चारणे अपेक्ष्यते तर्हि तत्र एकः एव वर्णः भवेत्। एतावन्तः वर्णाः कथं भवन्ति? स्थानं समानं चेदपि तेषां परस्परभेदः कथं भवति इति चिन्तनीयम्। तत्र अपरः अंशः अस्ति प्रयत्नः। प्रयत्नः सामान्यदृष्ट्या वदामः चेत् एफर्ट् इति भवति। तत्र उभयथा तत्र प्रयत्नः भवति। तद्विषये अपि वयम् इदानीं जानीमः। यदा स्थानं प्रयत्नांश्च सम्यक् जानीमः, पूर्णं जानीमः, तदा संस्कृते प्रत्येकं वर्णस्यापि पृथक् पृथक् ऐडेण्टिटी भवति। सर्वमपि समानं कयोरपि द्वयोः वर्णयोः न भवतः। So once we map those, there are three factors: स्थानं, आभ्यन्तरप्रयत्नः, बाह्यप्रयत्नः। एतत् सर्वं यदा योजयामः प्रत्येकं वर्णस्य पृथक् एकं what you call a map of that varna भवति। तत् तस्यैव भवति. It is a unique identification factor for that varna. अन्यस्य कस्यापि वर्णस्य सर्वं समानं न भवति। केषुचित् भागेषु तत्र तौल्यं भवेत्, किन्तु कुत्रचित् भागे भेदः अस्ति। तेनैव कारणेन सः वर्णः भिन्नः इति वयं ज्ञातुं शक्नुमः। तदेव शिक्षाशास्त्रस्य वैशिष्ट्यं संस्कृते। प्रायः इत्युक्ते पाणिनेरपि पूर्वकाले एव एतत् सर्वमपि सम्यक् निर्मितमासीत्। यतोहि पाणिनिः एतत् किं स्थानं किं प्रयत्नः किम् इत्यादि स्वस्य व्याकरणे न कथयति। केवलं सः स्थानं प्रयत्नः समानम् अस्ति चेत् सवर्णम्. So he takes it for granted that everybody knows about these divisions through शिक्षा. अतः पाणिनेः कालात् पूर्वम् अपि एषा सर्वापि व्यवस्था, स्थानविषये प्रयत्नविषये सर्वापि व्यवस्था ज्ञाता आसीत्, प्रसिद्धा आसीत् इति स्पष्टं ज्ञायते अस्माभिः। तत्र प्रत्येकं वर्णस्यापि इन् डेप्त् अनालिसिस्, तस्य उच्चारणं कथं भवति, तत्र के के अंशाः भवन्ति इति शिक्षाशास्त्रेण कृतमस्ति। पुनः वदामि, अत्र यदा वयं व्याकरणस्य अङ्गत्वेन एतत् पठामः तत्र सर्वेषाम् अंशानां ज्ञानं न भवति। यतोहि व्याकरणस्य किं लक्ष्यम्, अस्माकं कार्यं साधयितुं यावदपेक्षितं तावदेव वयम् अत्र पश्यामः। यदा शिक्षाशास्त्रमेव पूर्णतया पृथक् स्वातन्त्र्येण अधीयते तत्र इतोपि गभीराः अंशाः ज्ञातुं शक्यन्ते। तत्र प्रयत्नस्य आदौ तत्र वर्णानाम् उत्पत्तिः कथं भवति? केवलं किं मुखस्य चलनादिना अथवा जिह्वायाः चलनादिना वर्णानाम् उच्चारणम् इति न। तत्र शिक्षाशास्त्रे दीयते आत्मा बुद्ध्या समेत्यार्थान् मनोयुङ्क्ते विवक्षया मनः कायाग्निमाहन्ति स प्रेरयति मारुतम् मारुतस्तूरसि चरन् मन्द्रं जनयति स्वरं सोदीर्णो मूर्ध्न्यभिहतो वक्त्रमापद्य मारुतः वर्णान् जनयते। मया इदानीम् अ इति एकः वर्णः उच्चारणीयः चेत् तस्य कुतः आरम्भः इति चेत् आत्मा, तत्र चैतन्यरूपः कश्चित् भवेत्, नो चेत् विशिष्य वर्णानाम् उच्चारणं न शक्यते। अचेतनानि वस्तूनि अपि ध्वनिं कुर्वन्ति। कदाचित् फलं पतति अथवा शिलाखण्डः पतति, वृक्षः चलति, तत्र सर्वत्र ध्वनिः भवति, किन्तु वर्णः न भवति। तत्र आत्मा बुद्ध्या समेत्य आत्मबुद्धिसंयोगः भवति। अर्थान् मनोयुङ्क्ते विवक्षया,
दिस् आत्मबुद्धिसंयोगः मनसि विवक्षाम् उत्पादयति। तदा अस्माकं मनसि चिन्तनम् आगच्छति, मया इदानीं लघुकौमुदी पाठनीया इति मम मनसि यदा विवक्षा उत्पद्यते। अर्थान् युङ्क्ते विवक्षया, द मनः and the artha, I have some artha which I want to communicate through the speech. तत्र आरम्भः अस्ति। आत्मा बुद्ध्या समेत्य अर्थान् युङ्क्ते, मनः अर्थान् विवक्षया युङ्क्ते. So it creates a desire in the mind, vivaksha, to convey some artha. कस्यचित् अर्थस्य प्रतिपादनं कर्तव्यम् इति मनसि विवक्षा उत्पद्यते, वक्तुम् इच्छा विवक्षा। तदा मनः कायाग्निम् आहन्ति। मनः कायाग्निः, शरीरे यः वह्निरूपः अस्ति तस्य प्रेरणां करोति, सः मारुतं प्रेरयति। सः कायाग्निः वायुं प्रेरयति। शरीरं तु पाञ्चभौतिकमस्ति, तत्र सर्वेषां भूतानां सत्ता अस्ति। तत्र अग्नितत्वं यदस्ति तेन वायुतत्वं प्रेरितं भवति। So that is the physical air. So though we need the air to pronounce something, there is a lot of process behind it. सः मारुतं प्रेरयति। मारुतः तु उरसि चरन्। सः मारुतः वस्तुतः नाभिदेशे, तत्र परा पश्यन्ति मध्यमा वैखरी इत्यपि वाचः चत्वारः भेदाः उच्यन्ते। अत्यन्तं सूक्ष्मा वाग् अस्ति परावाक् इति। ततः पश्यन्ति मध्यमा वैखरी, अस्माभिः यः ध्वनिः श्रूयते सः वैखरीनादः इति। एतेषां सर्वेषां विषये शास्त्रेषु बहुधा चर्चा कृता। सः मारुतः वायुः उरसि, उरसि वक्षस्थलदेशे चरन् मन्द्रं जनयति स्वरं। तत्रापि ध्वनिः अस्ति, किन्तु सः सूक्ष्मः, अन्यैः श्रोतुं न शक्यते। सूक्ष्मध्वनेः उत्पादनं तत्र उरसि भवति। सः उदीर्णः मूर्ध्नि अपिहतः। स एव वायुः पुनः उपरि आगच्छति, तत्र ऊर्ध्वदेशे, मूर्ध्नि नाम शिरसि, so all the parts which make up the head, तत्र अभिहतः वक्त्रम् आपद्य, मुखं प्रविश्य ततः बहिरागच्छन् वर्णान् जनयते इति वर्णोत्पत्ति प्रकारः शिक्षाशास्त्रे वर्णितः। अस्य इतोपि गभीरः अर्थः मया नोच्यते, प्रस्तावनारूपेणैव एतदुक्तं। तत्र किमस्ति, किं ज्ञातव्यम् अत्र इति चेत्, तत्र वायोः चलनं, even after the sukshma nada is generated, it is an upward movement. So the whole path requires different kinds of efforts to generate the different letters, syllables. That is the concept. Tatra yatnah dvidha, द्विप्रकारकेण तत्र यत्नः भवति। आभ्यन्तरः बाह्यः च। आभ्यन्तरः इंटर्नल, बाह्यः इत्यस्य बहिः भवः बाह्यः एक्सटर्नल इत्युच्यते। किन्तु कस्मात् बाह्यः? यतोहि वर्णोच्चारणे सर्वम् अन्तः एव किल, बहिः कुत्रापि वर्णोच्चारणस्य इत्युक्ते अस्मभ्यं बहिः, outside ourselves there is nothing which generates the उच्चारण। यदा मया वर्णोच्चारणं क्रियते सर्वमपि अन्तः एव किल इति कश्चित् प्रश्नः ममापि बहुकालम् आसीत् वस्तुतः। तत्र उच्यते अग्रिम आभ्यन्तरः बाह्यः। आभ्यन्तरः इत्युक्ते मुखस्य अन्तः, मुखाद् बहिः इत्युक्ते अयं काकलकः इत्युच्यते। सो दिस् पोर्शन, द थ्रोट इज कॉल्ड काकलक। तत्र बहिः, अत्र एडम्स एपल इति वा किमपि वदन्ति, तत्र कश्चित् कण्ठदेशे अनुभूयते। सः काकलकः। तस्माद् उपरि यदस्ति मुखम् इति, तस्य अन्तः यः यत्नः भवति सः आभ्यन्तरः। ततः पूर्वं, so as the air is coming up from the uras, तत्र अस्मिन् प्रदेशे अस्माकं घोषतन्त्री वोकल कॉर्ड्स भवति।
तत्र यः यत्नः भवति सः बाह्यप्रयत्नः इति आभ्यन्तर-बाह्ययोः भेदः। आभ्यन्तरः मुखस्य आभ्यन्तरः, बाह्यः मुखाद् बाह्यः, not outside but inside, that is even before the mukha starts. अतः तत्क्रमेण यत्नः द्विधा इत्युच्यते। यत्नः नाम कः? जिह्वायाः अग्रमध्यमूलैः कण्ठादिस्थान अभिघातार्थं गलविवरस्य विकासाद्यर्थं च वायोः सहायभूता क्रिया प्रयत्नः इत्युच्यते इत्येवं व्याख्यानेषु दीयते। कः अर्थः? प्रयत्नः क्रिया, इट इज एन एक्शन। सहायभूता, साह्यं करोति। कस्य? वायोः। यः वायुः बहिर्निर्याति तस्य साहाय्यं करोति। Some movement of the parts of the mouth and the vocal cords which helps the vayu to come out. कथं? जिह्वायाः अग्रमध्यमूलैः कण्ठादिस्थान अभिघातार्थं. One is the movement of the tongue. जिह्वायाः चलनं भवति। जिह्वा इति यत्र भवति तत्र अग्रभागः अस्ति, मध्यभागः, मूलभागः इति। भिन्नानां वर्णानाम् उच्चारणे भिन्नस्य भागस्य चलनं भवति। एवं जिह्वायाः चलनेन स्थानस्य सम्बन्धः भवति, सः प्रयत्नः भवति गलविवरस्य विकासाद्यर्थम्। अनन्तरं तत्र द थ्रोट कैविटी यत्र घोषतन्त्री वोकल कॉर्ड्स विद्यन्ते तेषां विकासाद्यर्थं, टू ओपन देम और फॉर द वायु टू पुश थ्रू देम, तत्रापि प्रयत्नस्य अपेक्षा अस्ति। स एव प्रयत्नः। यत्नः प्रयत्नः उभयम् अत्र समानम्। आभ्यन्तरप्रयत्नः इत्युच्यते, बाह्यप्रयत्नः, तत्र सर्वत्र समानार्थकत्वेनैव प्रयोगः कृतः अस्ति। अग्रे पश्यामः। तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र प्रकृष्टः यत्नः प्रयत्नः आभ्यन्तरप्रयत्नः इत्यर्थः स्वीक्रियते, किन्तु सामान्यतः यदा वयं वदामः यत्नः प्रयत्नः अनयोः भेदः नास्ति, बाह्यप्रयत्नः इत्यपि व्यवहारः अस्ति। एषा क्रिया प्रयत्नः इत्युच्यते। तत्र भेदद्वयमस्ति, आभ्यन्तरप्रयत्नः बाह्यप्रयत्नः इति। ओष्ठादारभ्य काकलकपर्यन्तम् आस्यम्। आस्यं मुखम् इति पर्यायपदम्। अत्र ओष्ठादारभ्य काकलकपर्यन्तम् आस्यम् इत्युच्यते। काकलकः चुबुकस्य अधस्तात् ग्रीवायाम् उत्नतप्रदेशः। यथा मया उक्तम्, अत्र चुबुकं नाम छिन्, तस्य अधः अत्र there is a small protruded kind of a thing, तस्य काकलकम् इति नाम। एतावत् पर्यन्तम् अत्र यद् दृश्यते तत् काकलकं, तत्पर्यन्तं मुखम् अथवा आस्यम्। आस्यस्य अन्तर्गतप्रयत्नाः आभ्यन्तरप्रयत्नाः। काकलकस्य अधस्तात् आस्याद् बहिर्भूतप्रयत्नाः बाह्यप्रयत्नाः इति आभ्यन्तर-बाह्यप्रयत्नयोः भेदः भवति। आद्यः पञ्चधा। तयोः इदानीं किमुक्तम्? आभ्यन्तरः बाह्यः इति प्रयत्नद्वयम् उक्तं। तयोः प्रथमः, आद्यः नाम प्रथमः आभ्यन्तरप्रयत्नः, सः पञ्चधा। पञ्चविधाः आभ्यन्तरप्रयत्नाः सन्ति। के आभ्यन्तरप्रयत्नः नाम कः? आस्ये स्थितानां कण्ठादिस्थानानां यानि स्थानानि आस्ये नाम मुखे विद्यन्ते, कण्ठः, तालु, मूर्धा, दन्ताः, ओष्ठौ इति। जिह्वायाः अग्र-मध्य-मूलैः अभिघातकाः प्रयत्नाः। So the effort which is made to take the tongue, either the tip, the middle portion or the base of the tongue to that sthana. जिह्वा करणं स्थानानि, करणस्य स्थानस्य च सम्बन्धः यैः प्रयत्नैः कल्प्यते ते प्रयत्नाः आभ्यन्तरप्रयत्नाः इति उच्यन्ते।
आद्यः इत्युक्ते अत्र प्रथमः, तत्र प्रयत्नद्वयम् उक्तम्, आभ्यन्तरः बाह्यः इति। तत्र प्रथमः नाम आभ्यन्तरप्रयत्नः पञ्चधा भवति। स्पृष्ट, ईषत् स्पृष्ट, ईषद्विवृत, विवृत संवृत भेदात्, एते पञ्च आभ्यन्तरप्रयत्नाः। स्पृष्टप्रयत्नः, ईषत् स्पृष्टप्रयत्नः, ईषद्विवृतप्रयत्नः, विवृतप्रयत्नः, संवृतप्रयत्नः इति। तत्र स्पृष्टः प्रयत्नः नाम कः इति चेत् जिह्वायाः अग्रभागः वा मध्यभागः वा मूलभागः वा, whichever part, that part varies, तत्तद् वर्ण उत्पत्तिस्थानं सम्यक् स्पृशन्ति। जिह्वा स्थानं पूर्णतः सम्यक् स्पृशति, सः स्पृष्टः। यथा इदानीं च वर्गस्य उच्चारणम् अस्ति, उच्चारणं कृत्वा पश्यामः चेत् च, छ, ज, झ, ञ अथवा ट, ठ, ड, ढ, ण, एतेषाम् उच्चारणे तत्र जिह्वायाः अग्रभागः, ट इत्यत्र उच्चारणे जिह्वायाः अग्रभागः मूर्धानं सम्यक् स्पृशति। देयर इज कंप्लीट कांटेक्ट बिटवीन द टंग एंड द स्थान। त, थ, द, ध, न, प, फ, ब, भ, म सर्वत्र ओष्ठ्यवर्णानां विषये जिह्वा नास्ति। ओन्ली द टू ओष्ठास्, दे कम इन्टु फुल कंप्लीट कांटेक्ट विथ ईच अदर। सः प्रयत्नः स्पृष्टप्रयत्नः इत्युच्यते। ईषत् स्पृशन्ति इति ईषत् स्पृष्टः प्रयत्नः। ईषत् इत्युक्ते किञ्चित् इत्यर्थः। सो इफ यू नोटिस, च इत्यस्ति, य इत्यस्ति, उभयोः उच्चारणं कृत्वा पश्यामः चेत् चकारे यादृशः जिह्वायाः तालुनः च स्पर्शः भवति, तावत् यकारे न भवति। So yakara is a light touch. Okay. Cha is a complete touch. Ya is a lighter touch. अतएव सः ईषत् स्पृष्टः इत्युच्यते। समीप अवस्थान मात्रे सति ईषद् विवृतः। श इत्यस्य उच्चारणं कुर्वन्ति चेत् तालव्यः श अथवा मूर्धन्यः श। So if you observe very carefully, तत्र जिह्वायाः स्थानस्य च स्पर्शः न भवति। जिह्वा तालनः समीपं गच्छति अथवा मूर्धनः बहु समीपं गच्छति, किन्तु स्पर्शः नास्ति। य, श इत्येतयोः उच्चारणे स एव भेदः। य इत्यत्र स्पर्शः ईषदस्ति, श इत्यत्र तु स्पर्शः नास्ति। सो जिह्वा अस्ति, स्थानम् अस्ति चेत् तत्र कश्चित् अन्तरं भवति, अवकाशः अस्ति। ईषद्विवृत, सः बहु बृहत् अवकाशः अथवा अन्तरः न, किन्तु it's a very very minute space between the tongue and the sthana. स्पर्शः नास्ति। सः प्रयत्नः ईषद् विवृतः इत्युच्यते। दूरे विद्यमाने विवृतः। यदा तु ई इत्युच्यते तत्र वस्तुतः स्पर्शः न भवति। If you look at it, it is only a you almost have to imagine the tongue which is it's not going very close. तत्र ई इत्यत्र विवृतः, वस्तुतः स्वराणां लक्षणम् एव तत्। यत्र मुखं विवृतम् एव भवति। सर्वे स्वराः आङ्ग्लभाषायामपि यदा वोवेल्स् इत्यस्य लक्षणं दीयते तत्र ओपन् मौत् इत्येव लक्षणं। तत्र वस्तुतः मुखं विवृतं। द मौत् इस् नाट् ब्लाक्ड् बै द टङ्ग्. That is, there is no actual touch. So the distance is very clear. अतः तादृशः प्रयत्नः विवृतप्रयत्नः इत्युच्यते।
तत्र स्थानेन सह सम्बन्धः भवति. ई इत्युक्ते you can feel the tongue closest to the sthana, but it is not touching, it is not moving as near as the rest. तत्र च य श इ क्रमशः उच्चारणं कुर्मः चेत् तत्र अन्तरम् अधिकम् अधिकं जायते इति ज्ञायते. एते प्रयत्नाः स्पृष्ट ईषत् स्पृष्ट ईषद्विवृत विवृत प्रयत्नः. समानं स्थानं किन्तु जिह्वायाः तत्र स्थानेन सम्बन्धः यः प्रयत्नः अस्ति जिह्वायाः सः भिद्यते. संवृतप्रयत्नः इति अपरः प्रयत्नः अस्ति, बहु विशिष्टः प्रयत्नः. तस्य विषये अन्ते वदामि. आदौ एतान् चतुरः प्रयत्नान् दृष्ट्वा अन्ते संवृतप्रयत्नं जानीमः. एवञ्च आभ्यन्तरप्रयत्नाः पञ्चधा भवन्ति. स्पृष्ट ईषत् स्पृष्ट ईषद्विवृत विवृत संवृत इति भेदः. केषां वर्णानां कः प्रयत्नः भवति? तत्र स्पृष्टं प्रयतनं स्पर्शानां. वस्तुतः वाक्येन किमपि न ज्ञायते. किमुच्यते? येषां वर्णानां स्पृष्टः प्रयत्नः सः स्पर्शवर्णः. रिलेटेड. ओके. ईषत् स्पृष्टम् अन्तस्थानाम्. ईषद् विवृतं. प्लीज मेक अ करेक्शन. अत्र ईषद् विवृतम् इति भवेत्. ईषद् विवृतम् ऊष्मणां. विवृतं स्वराणां. ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं. कस्य वर्णस्य कः प्रयत्नः इत्युच्यते? स्पृष्टप्रयत्नः स्पर्शानां भवति. के स्पर्शाः इति चेत् अग्रे पुनः अस्माभिः मौखिकाभ्यासे अपि पठितं. कादयः मावसानाः. क ख ग घ ङ इत्यारभ्य प फ ब भ म एतत् पर्यन्तम्. अर्थात् सर्वाणि वर्गीय व्यञ्जनानि. तेषां स्पृष्टप्रयत्नः. ईषत् स्पृष्टम् अन्तस्थानां. य व र ल एतेषाम् उच्चारणे ईषत् स्पृष्टः प्रयत्नः. So there is a light touch of the tongue. ऊष्मणां. श श स ह इति ऊष्मवर्णाः. तेषाम् उच्चारणे प्रयत्नः ईषद्विवृतः इत्युच्यते. विवृतं स्वराणाम्. अ आ इ ई इत्यादि सर्वेषां स्वराणां विवृतप्रयत्नः. ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं. तत्र अकारस्य विषये विशेषः अस्ति. अ आ इत्युच्यते. यदा दीर्घः प्लुतः वा अकारः उच्चार्यते आ इति, तत्र मुखं पूर्णतया विवृतं भवति. किन्तु अ इति यदा उच्चारणं क्रियते तत्र so the openness of the mouth for the pronunciation for hrasva akara and for the dirgha or pluta akaras is different. Uchcharane eva jnayate. A iti yada uchyate, a iti yada uchyate, tatra bhedah asti. केवलं ह्रस्वस्य अवर्णस्य प्रयोगे यदा वयं रा म इति वदामः तत्र म इत्यत्र मा इति पूर्णं मुखं विवृतं कृत्वा उच्चारणं न क्रियते. सः ह्रस्वस्य अवर्णस्य बहु विशिष्टः प्रयत्नः अस्ति. संवृतप्रयत्नः इत्युच्यते. ह्रस्वस्य अवर्णस्य प्रयोगे संवृतप्रयत्नः. उच्चारणं यदा अस्माभिः पदानां क्रियते, यत्र कुत्रापि पदे ह्रस्वः अकारः अस्ति चेत् तत्र अ इति संवृतप्रयत्नः भवति. सर्वेषां स्वराणां तु विवृतप्रयत्नः भवति. तत्र अन्यः बहु विशिष्टः अंशः अस्ति. प्रक्रियादशायां तु विवृतमेव.
प्रक्रियादशा इत्युक्ते यदा अस्माभिः व्याकरणस्य किमपि कार्यं क्रियते, यथा देव आलयः इत्यस्ति, तत्र अस्माभिः सन्धिकार्यं करणीयम्। एकत्र ह्रस्वाकारः अस्ति, अन्यत्र दीर्घः आकारः अस्ति। इदानीं तयोः प्रयत्नः समानः वा भिन्नः वा इति प्रश्नः। यदि अहं हे देव मां रक्ष इति प्रयोगं करोमि, तत्र ह्रस्वस्य अकारस्य संवृतप्रयत्नः एव, तत्र सन्देहः नास्ति। किन्तु प्रक्रियादशायां यदा अस्माभिः व्याकरणदृष्ट्या तत्र प्रक्रिया दृश्यते, सन्धिः कथं करणीयः, समासः कथं करणीयः इत्यादि यदा प्रक्रियावस्थायां स्मः, प्रक्रिया इत्युक्ते डिरैवेशन् आफ् वर्ड्स्, प्रथमवर्गे मया दर्शितं। व्याकरणम् इत्युक्ते आदौ तत्र रम् धातुः अस्ति, तत्र कश्चित् प्रत्ययः योज्यते, ततः राम इति भवति, पुनः प्रत्ययः योज्यते इत्यादि, सा प्रक्रिया इत्युच्यते। तत्र यदा वयं पश्यामः, तत्र ह्रस्वस्य आकारस्य दीर्घस्य आकारस्य वा भेदः नास्ति, प्रयत्नभेदः नास्ति, सर्वे अपि अकारः इत्येव स्वीक्रियते, तस्य विवृतप्रयत्नः इत्येव स्वीक्रियते। यदा तु उच्चारणं क्रियते तदा तत्र संवृतप्रयत्नः इत्युच्यते। किमर्थम् एवम् इत्यादि अग्रे कदाचित् वक्ष्यामि। तत्र कारणमस्ति, सिद्धान्तकौमुद्याम् अस्य विषये एव महान् विचारः अपि दत्तः अस्ति। इदानीं तु एतत् ज्ञायते चेद् अलम्, यदा कुत्रापि पदे प्रयोगकाले यदा वयम् अकारस्य उच्चारणं कुर्मः, तत्र आ इति पूर्णं मुखम् उद्घाट्य न करणीयम्, अ इति उच्चारणं भवति। व्याकरणदृष्ट्या यदि मया तत्र सन्धिः दीयते, परस्परम् अ अस्ति आकारः अस्ति, तयोः प्रयत्नः समानः वा भिन्नः वा इति चिन्तयामः चेत् समानः। तत्र सर्वेषां स्वराणां यः विवृतप्रयत्नः स एव ह्रस्वस्य अकारस्यापि इति स्वीक्रियते as a part of the व्याकरण process. व्याकरणं समाप्य यदा प्रयोगं कुर्मः, तत्र उच्चारणे भेदः अस्ति। दीर्घ प्लुत आकारयोः ह्रस्वस्य अ इत्यस्य यः प्रयत्नः सः संवृतप्रयत्नः इत्युच्यते। एवञ्च आभ्यन्तरप्रयत्नान् स्मर्तुम् एतानि पञ्चवाक्यानि स्मर्तव्यानि अथवा चत्वारि वा स्मर्तव्यानि। संवृतप्रयत्नेन व्याकरणे किमपि न बोध्यते। सो संवृतप्रयत्न इस् फॉर ओन्ली उच्चारण, नॉट फॉर डूइंग एनीथिंग इन व्याकरण। सो स्पृष्टं प्रयतनं स्पर्शानाम्, ईषत् स्पृष्टम् अन्तस्थानाम्, ईषद् विवृतम् ऊष्मणां, विवृतं स्वराणाम् इति प्रयत्नभेदः। यथा अकूह विसर्जनीयानां कण्ठः इत्यादिना स्थानानि ज्ञातानि, एवम् एतैः वाक्यैः प्रयत्नाः ज्ञायन्ते। पुनः वदामि, एतानि सूत्राणि न, केवलं स्थानानि बोधयितुं सिद्धान्तकौमुद्याम् एवं लघुसिद्धान्तकौमुद्याम् एतानि वाक्यानि दीयन्ते। तत्र स्पृष्टं प्रयतनं स्पर्शानाम् इत्यस्ति। स्पर्शाः नाम के? कादयः मावसानाः स्पर्शाः। क ख ग घ ङ च छ ज झ ञ इत्यादि क्रमे क इत्यारभ्य मकार पर्यन्तम्, अर्थात् सर्वाणि वर्गीय व्यञ्जनानि ते स्पर्शाः भवन्ति। यणः अन्तस्थाः, य व र ल एतेषां वर्णानाम् अन्तस्थाः इति नाम अस्ति। शलः ऊष्माणः, श ष स ह एते वर्णाः ऊष्मवर्णाः इत्युच्यते। अचः स्वराः, अच् अ आ इ ई अच् प्रत्याहारः ज्ञायते, ते स्वराः भवन्ति। ततश्च स्पृष्ट ईषत् स्पृष्ट ईषद् विवृत विवृत प्रयत्नाः एतेषां वर्णानां भवन्ति। ह्रस्वस्य अवर्णस्य प्रयोगे संवृत प्रयत्नः भवति। अत्र पुनः वदामि, प्रयत्नः इति पुल्लिङ्गे पदमस्ति, प्रयतनम् इति नपुंसकलिङ्गे अस्ति। उभयं वक्तुं शक्यते। स्पृष्टः चेत् प्रयत्नः,
Sprushtam chet prayatanam. So you can either say sprushtaha or sprushtam. Ubhayam sadhu. Kripaya tadvishaye भ्रमः मास्तु. स्पृष्टम् इत्यपि वक्तुं शक्यते तत्र प्रयतनम् इत्यस्य अध्याहारं कर्तुं शक्नुमः स्पृष्टः प्रयत्नः प्रयत्न शब्दः उपयुज्यते चेत् तत्र स्पृष्टः ईषत् स्पृष्टः ईषद्विवृतः विवृतः संवृतः प्रयत्नः इति विशेषण विशेष्य भावेन यत्र उपयुज्यते तत्र लिङ्गं दृष्ट्वा प्रयोगः करणीयः इत्येवम् अस्माभिः अद्य आभ्यन्तरप्रयत्नानां विषये ज्ञातं बाह्यप्रयत्नानां विषये अग्रिमवर्गे पश्यामः इदानीम् अत्र अभ्यासं कुर्मः अनन्तरं प्रश्नानां समयः अस्ति चेत् उत्तरं वक्ष्यामि प्रथमः प्रश्नः सरलः आभ्यन्तरप्रयत्नः निर्देष्टव्यः तस्य वर्णस्य वक्तुम् इच्छन्ति चेत् हस्तमुन्नयन्तु चम्पकलक्ष्मी भगिनी Yes, madam. Chakarata sprishtah. स्पृष्टः स्पर्शानां स्पृष्टः सम्यक् तत्र स्पृष्टं प्रयत्नं स्पर्शानाम् इत्युच्यते तत्र च इति स्पर्शवर्णः वर्गीयव्यञ्जनं तत्र स्पृष्टः प्रयत्नः भवति धन्यवादाः गीता भगिनी ईषत् स्पृष्टम् र इत्यस्य ईषत् स्पृष्टः प्रयत्नः सम्यक् सो ईषत् स्पृष्टम् अन्तःस्थानां र इत्यस्य ट इत्यस्य यावत् स्पर्शः भवति तावत् र इत्यत्र न भवति यदा वयं किम् एम्फसिस् दत्वा वक्तुं प्रयत्नं कुर्मः र इति किं कन्नड भाषायाम् ओत्ति हेळोदु इति वदन्ति तदा तु कदाचित् स्पर्शः अनुभूयेत वस्तुतः उच्चारणे तत्र ईषत् स्पृष्टः एव ट इत्यत्र यथा पूर्णः स्पर्शः भवति तथा र इत्यत्र न भवति कलावती भगिनी हेलो औकारः औकारः विवृतं स्वराणां सो विवृतं विवृतः प्रयत्नः औकारः स्वरः अस्ति अतः विवृतः प्रयत्नः औ so if you notice the lips are only rounded even for u or u प इत्युक्ते ओष्ठयोः परस्परं स्पर्शः भवति किन्तु यदा उ अथवा ऊ एवं औ इत्यत्र ओष्ठयोः पूर्णतः स्पर्शः न भवति दे आर राउंडेड अतः ओष्ठः स्थानम् इति ज्ञायते किन्तु तत्र विवारः देयर इज अ गैप द ओ शेप ऑफ द माउथ is there so that it is still vivrata prayatna au iti uchcharane mukhasya purnatah pidhanam na bhavati द्वितीयः प्रश्नः अस्ति excuse me just one moment द्वितीयः प्रश्नः अस्ति समानस्थान आभ्यन्तरप्रयत्नयुक्तान् वर्णयुग्मान् चिनुत गतवर्गे यदधीतम् अस्मिन् वर्गे यदधीतम् उभयं मेलयित्वा द्वयोः वर्णयोः
स्थानम् आभ्यन्तरप्रयत्नः उभयं द्रष्टव्यं कयोः समानमस्ति उभयं समानमस्ति स्थानमपि समानमस्ति आभ्यन्तरप्रयत्नः अपि समानः अस्ति इति वक्तव्यम् अर्थात् आदौ किं स्थानम् उभयोः इति वक्तव्यं कः प्रयत्नः समानं वा न वा इति वक्तव्यम् आदौ उकारः ह्रस्वः अस्ति ऊ इति दीर्घः अस्ति श्रीहरि आं भगिनि उभयोरपि समं स्थानं किं स्थानम् स्थानम् ओष्ठम् ओष्ठौ प्रयत्नः विवृतम् उभयोरपि विवृतप्रयत्नः सम्यक् विवृतप्रयत्नः सो उभयोः स्थानम् अपि समानम् ओष्ठौ स्थानं प्रयत्नः विवृतः अतः स्थान आभ्यन्तरप्रयत्न साम्यम् अस्ति रेफः षकारः सुधा भगिनी सुधा श्रीकांत श्रूयते वा? श्रूयते आम् श्रूयते रटुरषाणां मूर्धा द्वयोरपि मूर्धनि अस्ति वा? मूर्धा स्थानम् आभ्यन्तरप्रयत्नः आभ्यन्तर प्रयत्नं ईषत् स्पृष्टं कस्य ईषत् विवृतं कस्य ईषत् स्पृष्टं कस्य ईषद् विवृतम् षकारस्य ईषद् विवृतं रकार रेफस्य ईषद् स्पृष्टमस्ति सम्यक् अतः साम्यं नास्ति स्थानं समानं भवति मूर्धा इति किन्तु प्रयत्नः भिन्नः रेफस्य ईषत् स्पृष्टः प्रयत्नः षकारस्य ईषद् विवृतः प्रयत्नः अन्तिमम् उमेश महोदय श्रूयते वा भगिनि श्रूयते समानं समानं किं स्थानम् इचुयशानां तालु स्थानं एतत् स्पृष्टः प्रयत्नः स्पृष्टप्रयत्नः सम्यक् वर्गीयव्यञ्जनम् इत्यतः स्पृष्टः प्रयत्नः स्थानमपि समानम् अस्ति एतादृशमेव गृहकार्यमस्ति तत् कुर्वन्तु तत्र प्रश्नाः 2-3 निमेषेषु यथाशक्ति प्रश्नानाम् उत्तरं दास्यामि ऊष्मणां वा ऊष्माणां वा इति प्रश्नः ऊष्मणाम् इत्येव ऊष्माणाम् इति न साधु ऊष्मन् इति नकारान्तः शब्दः तत्र ऊष्मणाम् इति षष्ठी बहुवचनरूपम् ऊष्मणां प्रयत्नः ईषद्विवृतः संवृतप्रयत्ने सर्वेषां षण्णां ह्रस्व अकाराणां समानं भवति वा इति आम् सर्वेषामपि ह्रस्व अकाराणां समानं भवति संवृतप्रयत्नः भवति रकारः इति वक्तुं शक्यते वा इति तत्र विशिष्य रकारः इति प्रयोगः न श्रूयते रेफः इत्येव प्रयोगः प्रसिद्धः अस्ति अन्येषां सर्वेषां वर्णानां कार इति प्रत्ययः भवति अत्र तु रेफः इत्येव कादयः मावसानाः इति तेषां प्रत्याहारः भवति वा ञै इति
माहेश्वरसूत्रानुगुणं कुर्मः चेत् तत्र प्रत्याहारः भवति न्यामाङ्गणम् इत्यारभ्य कपै पर्यन्तं, किन्तु सः प्रत्याहारः कुत्रापि व्याकरणे न उपयुक्तः। यमवर्णाः के इति, यमवर्णाः वेदेषु एव दृष्टाः केचित् वर्णाः। तत्र अग्निः इत्यादिषु यदा पञ्चमवर्णः भवति तत्र मध्ये कश्चित् विशिष्टः वर्णः यम नामकः भवति। लौकिकसंस्कृते तस्य प्रयोगः नास्ति। दीर्घ प्लुत अकाराणां विवृतः प्रयत्नः ह्रस्वस्य अकारस्यापि व्याकरणदृष्ट्या विवृतः प्रयत्नः। तत्र कथम् इति अग्रिमवर्गे ज्ञायते किम् इति। यदा वयं सवर्णसंज्ञां पश्यामः तत्र पश्यामः तद्विषये। अवसानाः इत्युक्ते अन्ताः इत्यर्थः। कादयः मावसानाः, ककारादारभ्य मकारपर्यन्तम्। अवसानः नाम अन्तः इत्यर्थः। कवर्गे स्पर्शः अस्ति वा इति प्रश्नः उत्तमः प्रश्नः। तत्र यदा वयं यथा कवर्गस्य कण्ठः स्थानं, तत्र जिह्वामूलस्य कण्ठेन सह there is a light constriction which you can feel. Ka, when we say ka, kha, ga, gha, nga, and ha इत्यस्य क इत्यस्य कश्चित् भेदः दृश्यते, तत्र स्पष्टं न ज्ञायते, यतोहि जिह्वायाः मूलम् एव तत्र कण्ठस्य समीपम् अस्ति, किन्तु भेदः अस्ति। अभिघातकं means it is just hitting. So jihva yaha abhighatah nama the hitting of that sthana by the tongue ityarthah. आभ्यन्तरप्रयत्नः पञ्चधा इत्यत्र पञ्चधाः इति वा पञ्चधा इति वा पञ्चधा इत्येव तत्र पञ्चधा इति अव्ययम्। आभ्यन्तरप्रयत्न is of 5 types. So पञ्चधा इत्येव। अस्तु, तर्हि अन्येषां प्रश्नानाम् अहम् उत्तराणि तत्र अपलोड करिष्यामि। गतवर्गस्य ये प्रश्नाः आसन् तेषाम् उत्तराणि अद्यैव स्थापितानि सन्ति, अस्य वर्गस्य अपि स्थापयिष्यामि। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। धन्यवादाः। भानुवासरे अभ्यासचर्चा भविष्यति। वर्णोत्पत्तिस्थानानि अभ्यन्तरप्रयत्नाः, एतयोः अभ्यासस्य चर्चा भविष्यति। कृपया गृहे अभ्यासं कृत्वा आगच्छन्तु, तत्र उत्तराणि ज्ञातुं शक्नुवन्ति।